नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवधमहाकाव्यस्य दशमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। दितिः का कश्यपस्य भार्या। शब्दार्थ शब्दस्यार्थः कः। पदार्थः निषूदनम् इत्युक्ते किम्। भूत परमैश्वर्य निवर्तकम् हिरण्यकशिपुः हिरण्यपूर्वात् कम् जना प्रचक्षते। कशिपुं दितेः पुत्रः कः। हिरण्यकशिपुः। संवत्सरः इत्यस्यार्थः कः। मत्सरेण सहितं हिंसा इत्यर्थः। मत्सर कारणात् कः असुरत्वम् आप्नोत्। हिरण्यकशिपुः चिराय नामकीं बहुकालाय द्युषदाः के देवाः। देवतानां मानसेषु कः भयमुत्पादयत्। हिरण्यकशिपुः। अन्यशुभेभ्यः ये द्विषन्ति ते के भवन्ति। राक्षसाः। दिशामधीशाः के दिक्पालाः। कति दिशाः भवन्ति। दश दिशाः। कति दिक्पालाः सन्ति। दश दिक्पालाः सन्ति। चतुर्दिक्पालाः के भवन्ति। इंद्र यम वरुण कुबेराः। चतुराः दिक्पालान् कः अपीडयत्। हिरण्यकशिपुः। अयशस्करम् इत्युक्ते किम्। अकीर्तिकरम्। प्रवादः कः लोकनिन्दा। लक्ष्मीः चतुरः दिक्पालान् त्यक्त्वा कस्य सेवाम् अकरोत्। हिरण्यकशिपोः। कस्माल्लक्ष्म्याः नाम चञ्चला भवति। यदा लक्ष्मीः चतुरः दिक्पालान् त्यक्त्वा गतवती हिरण्यकशिपोः सेवाम् अकरोत् तदारभ्य लक्ष्म्याः नाम चञ्चला अभवत्। चञ्चला का लक्ष्मीः। रागहृता का लक्ष्मीः। श्रीः का लक्ष्मीः। पुराणी कानि नगराणि। दुर्गाणि कानि। प्राकारपरिखादिनी। निशातानित्युक्ते किम्। तीक्ष्णम् अथवा निशीतम्। बलानि कानि। सैन्यानि। कंचुकाः के वारणाः। नाकिनाः के देवाः। नाकशब्दस्यार्थः कः। स्वर्गाः। हिरण्यकशिपोः भयादेव के सावधानाः अभवन्। देवाः सञ्चरिष्णुः कः लक्ष्मीः। भुवनान्तरेषु का सञ्चरते लक्ष्मीः। त्रिदशाः के देवाः। त्रिसन्ध्यम् किम्। प्राह्न पराह्न मध्याह्नम् इति। देवतानां संख्या कियती भवति। 33। कति आदित्याः भवन्ति। 12 आदित्याः भवन्ति। कति रुद्राः भवन्ति। 11 रुद्राः। कति वसवः भवन्ति। 8 वसवः। कति प्रजापतयः भवन्ति। 1। कति वसत्काराः भवन्ति। 1। सर्वम् आहत्य कति प्रकारकाः देवाः भवन्ति। 33। हिरण्यकशिपुं के नमश्चक्रुः। सर्वे ऋषयः 33 प्रकाराः देवाः इत्यर्थः। स्वेच्छाचारी कः
हिरण्यकशिपुः त्रिसन्ध्यं कं नमस्करोत् हिरण्यकशिपुं नृसिंहः कः भगवान् विष्णोः नृसिंहावतारं धृत्वा भगवान् विष्णोः कं अमारयत् हिरण्यकशिपुं सता का जटा अथवा केसरः सेही का सिंह संबंधी अथवा सिंहाकारः कलुः का शरीरम मुग्धकांतास्तन इत्यस्यार्थः कः सुंदर स्त्री कुचः मुग्धकांतास्तन संगभंगुराः कः हिरण्यकशिपुः केनास्त्रेण विष्णोः हिरण्यकशिपोः वधम् अकरोत् नखास्त्रेण विष्णोः हिरण्यकशिपोः कीदृशं स्थानं विदारयत् वक्षस्थलं विष्णोः केनावतारेण हिरण्यकशिपोः वधम् अकार्षीत् नृसिंहावतारेण अथवा नरसिंहावतारेण सिंह शरीरधारी कः भगवान् विष्णोः हिरण्यकशिपुः भगवतः शंकरात् कीदृशं वरम् अयाचत हिरण्यकशिपुः भगवतः शंकरात् वरद्वयम् अयाचत यत् केनापि नक्षत्रेण लग्नेन दिने रात्रौ पक्षे मासे वर्षे केनापि देवेन गंधर्वेण मनुष्येण पशुना पक्षिणा कीटेन पतंगेन न वा अहं मरिष्यामि तदा शिवः तथास्तु इत्युक्तवान् प्रह्लादः कस्य परमभक्तः आसीत् विष्णोः। अद्य एतावत्पर्यन्तं वयं दशमभागस्य विषये आलोचनां कृतवन्तः। श्वः एकादशभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।